जय सोमनाथ। विश्व संस्कृत दिवसस्य शुभ अवसरे अस्मिन् भवतां सर्वेषां कृते हार्दाः शुभकामनाः। मित्राणि, संस्कृतं न केवलं भाषा अपितु भारतीयमानवसमाजस्य जीवनमूल्यम् आत्मरूपेण च राजते। इयं हि संस्कृतभाषा अस्माकं भारतीयसंस्कृतेः सम्पोषिका संवर्धिका च अस्ति। भारतीयज्ञानपरम्परायाः विकाससन्दर्भे विकसितभारतराष्ट्रनिर्माणे च संस्कृतं मूलाधाररूपेण कार्यं करिष्यति च। अतः भवन्तः सर्वे संस्कृतज्ञाः, संस्कृत अनुरागिणः सर्वेपि संस्कृतं वदन्तु, विकसितभारतनिर्माणे सहयोगं कुर्वन्तु। जयतु भारतं, जयतु संस्कृतम्।